कल्याणवृष्टिभिरिवामृतपूरिताभिः कल्याणवृष्टिभिरिवामृतपूरिताभिः लक्ष्मी स्वयं वर्णमङ्गलदीपिकाभिः लक्ष्मी स्वयं वर्णमङ्गलदीपिकाभिः सेवाभिरम्भ तव पादसरोजमूले सेवाभिरम्भ तव पादसरोजमूले नाकारि किं मनसि भाग्यवतां जनानां नाकारि किं मनसि भाग्यवतां जनानाम् एतावदेव जननि स्पृहणीयमास्ते एतावदेव जननि स्पृहणीयमास्ते त्वद्वन्दनेषु सलिलस्थगिते च नेत्रे त्वद्वन्दनेषु सलिलस्थगिते च नेत्रे सान्निध्यमुद्यतरुणायुतसोदरस्य सान्निध्यमुद्यतरुणायुतसोदरस्य त्वद्विग्रहस्य परया सुधयाप्लुतस्य त्वद्विग्रहस्य परया सुदयाप्लुतस्य ईशत्वनाम कलुषाः कतिवा न सन्ति ईशत्वनाम कलुषाः कतिवा न सन्ति ब्रह्मादयः प्रतिभवं प्रलयाभिभूताः ब्रह्माद्यः प्रतिभवं प्रलयाभिभूताः एकस्य एव जननी स्थिरसिद्धिरास्ते एकः स एव जननी स्थिरसिद्धिरास्ते ह्यः पादयोस्तव सकृत् प्रणतिं करोति यः पादयोस्तव सकृत् प्रणतिं करोति ह्यः पादयोस्तव यः पादयोस्तव सकृत् सकृत् प्रणतिं करोति प्रणतिं करोति लब्ध्वा सकृत् त्रिपुरसुन्दरितावकीनम् लब्ध्वा सकृत् त्रिपुरसुन्दरितावकीनम् कारुण्यकन्दलितकान्तिभरं कटाक्षम् कारुण्यकन्दलितकान्तिभरं कटाक्षम् कन्दर्पकोटिसुभगास्त्वयि भक्तिभाजः गन्धर्वकोटिसुभगास्मयि भक्तिभाजः सम्मोहयन्ति सम्मोहयन्ति तरुणीर्भुवनत्रयेऽपि भुवनत्रयेऽपि सम्मोहयन्ति तरुणीर्भुवनत्रयेऽपि सम्मोहयन्ति तरुणीर्भुवनत्रयेऽपि ह्रीङ्कारमेव तव नाम गृह्णन्ति वेदा ह्रीङ्कारमेव तव नाम गृह्णन्ति वेदा मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे त्वत्संस्मृतौ तत्संस्कृतौ यमभटाभिभवं विहाय यमभटाभिभवं विहाय दीव्यन्ति नन्दनवने सह लोकपालैः दीव्यन्ति नन्दनवने सह लोकपालैः अन्तःपुरामधिगलं परिपीयमानः अन्तःपुरामधिगलं परिपीयमानः क्रूरः कथं न भविता गरलस्य वेगः क्रूरः कथं न भविता गरलस्य वेगः नाश्वासनाय यदि मातरिदं तवार्धम् नाशाश्वनाय यदि मातरिदं तवार्धम् देहस्य शश्वतमृता प्लुतशीतलस्य देहस्य शश्वतामृता प्लुतशीतलस्य
करुणाकरसूते देवी त्वदङ्घ्रि सरसि रुहयो प्रणामः देवी त्वदङ्घ्रि सरसि रुहयो प्रणामः किं च स्फुरन्मकुटमुज्ज्वलमातपत्रम् किं च स्फुरन्मकुटमुज्ज्वलमातपत्रम् द्वे चामरे च महतीं वसुधां ददाति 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 कल्पद्रुमैरभिमत प्रतिपादनेषु कल्पद्रुमैरभिमत प्रतिपादनेषु कारुण्यवारिधिभिरम्ब भवत्कटाक्षैः कारुण्यवारिधिविरम्भवत्कटाक्षैः आलोकय त्रिपुरसुन्दरि मामनाथम् आलोकय त्रिपुरसुन्दरि मामनाथम् त्वय्येव भक्तिभरितं त्वयि बद्धतृष्णम् त्वय्येव भक्तिभरितं त्वयि बद्धतृष्णम् अन्तेतरेष्वपि मनांसि निधाय चान्ये हन्ते तरेष्वपि मनांसि निधाय चान्ये भक्तिं वहन्ति किल पामरदैवतेषु भक्तिं वहन्ति किल कामरदैवतेषु त्वामेव देवि मनसा समनुस्मरामि त्वामेव देवि मनसा समनुस्मरामि त्वामेव नौमि शरणं जननि त्वमेव त्वामेव नौमि शरणं जननि त्वमेव लक्ष्येषु सस्वपि कटाक्षनिरीक्षणानां लक्ष्येषु सरस्वती कटाक्षनिरीक्षणानाम् आलोकय त्रिपुरसुन्दरि मां कदाचित् आलोकय त्रिपुरसुन्दरि मां कदाचित् नूनं मया तु सदृशं करुणैकपात्रम् नूनं मया तु सदृशं करुणैकपात्रम् जातो जनिष्यति जनो न च जायते वा जातो जनिष्यति जनो न च जायते वा ह्रीं ह्रीमिति प्रतिदिनं जपतां तवाख्यां ह्रीं ह्रीमिति प्रतिदिनं जपतां तवाख्याम् किं नाम दुर्लभमिह त्रिपुराधिवासे किं नाम दुर्लभमिह त्रिपुराधिवासे मालाकिरीटमदवारणमाननीया मालाकिरीटमदवारणमाननीया तां सेवते वसुमती स्वयमेव लक्ष्मीः तां सेवते वसुमती स्वयमेव लक्ष्मी तां सेवते वसुमती स्वयमेव लक्ष्मीः तां सेवते वसुमती स्वयमेव लक्ष्मीः सम्पत्कराणि सकलेन्द्रियनन्दनानि सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षि साम्राज्यदाननिरतानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु नान्यम् मामेव मा
कल्पोपसंहृतिकल्पितताण्डवस्य देवस्य खण्डपरशोः परभैरवस्य देवस्य कण्डपरशोः परभैरवस्य पाशाङ्कुशैक्षवशरासनपुष्पबाणा पाशाङ्कुशैरवशरासनपुष्पबाणा सा साक्षिणी विजयते तव मूर्तिरेका सा साक्षिणी विजयते तव मूर्तिरेका लग्नं सदा भवतु मातरिदं तवार्धं लग्नं सदा भवतु मातरिदं तवार्धं तेजः परं बहुल कुङ्कुमपङ्कशोणम् तेजः परं बहुलकुङ्कुमपङ्कशोणम् भास्वत्किरीटममृतांशुकलावतंसं वासत्किरीटममृतांशकलावतंसं मध्ये त्रिकोणनिलयं परमामृतार्द्रम् मध्ये त्रिकोणनिलयं परमामृतार्धम् ह्रीङ्कारमेव तव नाम तदेव रूपम् ह्रीङ्कारमेव तव नाम तदेव रूपम् त्वन्नाम दुर्लभमिह त्रिपुरे गृह्णन्ति त्वन्नाम दुर्लभमिह त्रिपुरे गृह्णन्ति त्वत्तेजसा परिणतं वियदादिभूतम् तेजसा परिणतं वियदादिभूतं सौख्यं तनोति सरसीरुहसंभवादेः सौख्यं तनोति सरसीरुहसंभवादे ह्रीङ्कारत्रयसम्पुटेन महता मन्त्रेण सन्दीपितम् ह्रीङ्कारत्रयसम्पुटेन महता मन्त्रेण सन्दीपितम् स्तोत्रं ह्यप्रतिवासरं तव पुरो मातर्जपेन्मन्त्रवित् स्तोत्रं मे प्रतिवासरं तव पुरो मातर्जपेन्मन्त्रवित् तस्य क्षोणिभुजो भवन्ति वशगा लक्ष्मीश्चिरस्थायिनी तस्य क्षोणिभुजो भवन्ति वशगालक्ष्मीश्चरस्थायिनी वाणी निर्मलसूक्तिभारभरिता जागर्ति दीर्घं वयः वाणी निर्मलसूक्तिभारभरिता जागर्ति दीर्घं वयः तस्य क्षोणिभुजो भवन्ति वशगा लक्ष्मीश्चिरस्थायिनी तस्य क्षोणिभुजो भवन्ति वशगा लक्ष्मीश्चरस्थायिनी वाणी निर्मलसूक्तिभारभरिता जागर्ति दीर्घं वयः वाणी निर्मलसूक्तिभारभरिता